विश्वाक्षामद्देवो अधितरुतादग्निः तत्नोषकमेद्यो अध्वरेषु सनाच भूतानुपश्यहस्ते भूति हो गई पांचा आग्ने तरवं विप्रे तदभ्यजुसोभगमाजस्वा गोभरजुष्टमेजं शिक्षं तवे इन्द्रो विष्णुर्नसञ्चरेम नागस्तवृष्टमसंवसारो वैष्णवेन्द्रो प्रियमादिगस्ता नागस्तवृष्टमसंवसारो वैष्णवेन्द्रो प्रियमादिगस्ता आस्याजनाजविद्महे कन्याकुमारदेवहे तन्नो दुर्गः प्रचोदयात् श्री महाकाली महालक्ष्मी महासरस्वत्यै नमो नमः श्री गुरुभ्यो नमः हरिः ओम् अष्टैजमानस्य श्रीवान् श्रीमद्गोत्रोद्भवस्य गोत्रो पैटुपालगोत्रोद्भवस्य श्रीनिवासरावदेस्य भाग्यरेखा नाम्नि महेश्वरी नाम्नि लावण्या नाम्नि सहकुटुम्बस्य सद्गोत्रं చెప్పండి సార్ గోత్రం చెప్పండి సార్ పిండాల గోత్రం అట పిండాల గోత్రోద్భవस्य రవీంద్ర రెడ్డి నామదేశ్య శ్రీదేవికా నామ్ని అర్చన నామ్ని హేమలత ప్రసాద్ రెడ్డి నామదేశ్య సహకుటుంబस्य సార్ పక్షపాల గోత్రోద్భవस्य రవీంద్రనాథ్ ధనలక్ష్మి नाम्नी धनलक्ष्मी नाम्नी सपरिवार सहकुटुम्बस्य अम्मा इंका చెప్పేవాళ్ళు ఉన్నారా అయిపోయారా క్షేమశ్రీమశ్రీరజీరజోయాయురారోగ్యమనో వాంఛాఫల ప్రసాద సిద్ధిరస్తు ఓం नमस्ते परसुंदरे हृदयदेवी शिरोदेवी शिखादेवी नेत्रदेवी हस्तदेवी कामेश्वरे भगवानने नित्यकृण्ये बेरुण्डे लक्ष्मीवासने महाभद्रेश्वरे शुभदोदे तरुदे कुलसुंदरे नित्ये नीलपताके विजये सर्वमंगले ज्वालामहने चित्रे महानित्ये परमेश्वरी मित्रेशमयि शिष्टिशमयि बुद्धिशमयि तिर्यनाथामयि लोकमुद्रामयि अगस्तामयि कालतापनमयि धर्मचार्यामयि मुक्तकेशीश्वर मयि दीपगणनाथमयि वासुदेवमयि अनेन प्रेमासिद्धे निगमासिद्धे कर्मासिद्धे महिमासिद्धे ईश्वरसिद्धे प्राकामसिद्धे गुप्तसिद्धे इच्छासिद्धे अनेन ब्राह्मे माहेश्वरी विजयवा गोमारे वैष्णवे तदा द्वाराच चन्द्राणि चामुण्डा सप्तमात्रः अष्टादश शक्तिपीठस्वरूपिणी महामङ्गलगौरी देवतायै नमो नमः ओम तिरंगवर्णां वर्णीं सुवर्णरजतस्वजां चन्द्रां निरन्मयीं लक्ष्मीं जातवेदो महावः सा महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्देयं कामश्चं पुरुषानहम् अश्वपूर्वामतमध्यामस्तिनाथप्रबोधिनी श्रियं देवी महोपजे श्रीर्मादेवरचितां कांसोऽस्मिसंविरण्यप्राकारां मार्दां जलं तीं दृप्तां दर्पयन्तीं पद्मे चितां पद्मवर्णां तामिव पुष्पये श्रियं चन्द्रां प्रभातां यशतां जलन्तीं श्रियं लोके देवजिष्टामदारां त्वां पद्मनीमीं शरणमहं प्रपद्ये अलक्ष्मीरमे नश्यतां त्वां नमामि आदित्यवर्णे तपसोऽधियातो वरत्करोक्षोदबिल्वः तत्त्वफलानतपदानुदन्तमायान्तराया च वाक्यानलक्ष्मीः उभयतुवां देवस्य कवीर्दस्य मनादः रातरबोधोऽस्मिराश्रेऽस्मिन् कीर्तिमत्वं ददातु मे युक्तिपादामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतमसमर्त्यं च सर्वान् युग्ममे गुणात् गन्धद्वारां दुरादर्शां वित्तमुष्टाङ्गरीशनीं ईश्वरेकं सर्वभूतानां स्वामियोपक्वयेत्रियं श्रीर्णे वजतु अलक्ष्मीर्णे नश्यतु मनसः काममाकूतिं वाजस्तत्तमजीमहि पशूनागौरोपमन्यस्तमैशीर्षेतामजः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीं आपश्चुदन्तचित्राणि चिक्लेतमसमे गृहे यजदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः सा महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दाशोत्वाहां विन्देयं पुरुषानहं लक्ष्मीं क्षीरतमुद्रराजतनयां श्रीरङ्गदामीश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां पुरां श्रीमन्मन्दकटाक्षलब्धब्रह्मेन्द्रगङ्गाधरां तां त्रैलोककुटुम्बिनीं सरजतामन्दे मुकुन्दप्रियां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी धरलक्ष्मी च प्रसन्नामो सर्वदा वराङ्कुशो वासमदभद्रां करदवहन्तं कमलाधरस्तां बालाककोटिप्रदवां श्रीत्रामदेवं वाङ्गदेश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये गौरी नारायण नमोऽस्तुते ओम कुमार नमः ओम दाक्षायिन्ये नमः ओम गौरीये नमः ओम काल्ये नमः ओम हिमावत्ये नमः ओम शिवान्ये नमः ओम भवान्ये नमः ओम रुद्राय
भवान्यै नमः ओ चण्डिकाय नमः ओम अंबिकाय नमः ओम मार्याय नमः ओ दाक्षायिन्यै नमः ओम गिरिजाय नमः ओ मेनकात्मजाय नमः ओ स्कन्दमाता नमः ओ दयाशीला नमः ओ भक्तरक्षा नमः ओम भवान्यै नमः ओ लावण्यारते नमः ओ सर्वसुखप्पा नमः ओ महादेव्यै नमो नमः नानाविधपरिमलपत्रपुष्प अक्षतान् समर्पयामि पुष्पैः पूजयामि ओम उमाय नमः गात्यायिन्यै नमः गौर्यै नमः गायै नमः हिमावत्यै नमः शिवान्यै नमः भवान्यै नमः रुद्रान्यै नमः चण्डिका नमः अम्बिका नमः आर्या नमः दाक्षायिन्यै नमः गिरिजा नमः मेनकात्मजाय नमो नमः नानाविधपरिमलपत्रपुष्पक्षतान् समर्पयामि हरिद्राभीतसंयुक्ता सर्वाभरणभूषिता सर्वालङ्कारमुख्याहि देवत्वं प्रदोक्ता कुङ्कुमं काञ्चनं दिव्यं कामिन्यां कामसम्भवं कुङ्कुमेनातिशम्भो अतः शान्तिं प्रयच्छ मे नानाविधपरिमलपत्रपुष्पक्षतान् समर्पयामि औदरार्थं कोबरिकाय इच्छारा अगरबत्ती इदा तीर्थमा ओम निशिति ओम जातवेदते सर्वा मधोमरादि यतो नदः दिवेदः तरः परिजादुर्गान् विश्वानावे वसन्तं दुर्दा लक्ष्मीः तामग्रवरणां तवदात् फलन्तीं वैरोचनीं कर्मफले दुरिष्टां दुर्गां देवीं शरणमहं प्रपद्ये शतरस्तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् पंक्ति दुर्गान् विश्वा पूर्णवृद्धे बहुलान पूर्वे भवातोकाय धनयाय संयोः विश्वाननो दुर्गः जातवेदत्तं नावादुरुदादवर्षि अग्ने अद्रवन्मदगुणान्नो अस्माकं गोतविदाधनोनां विश्वाक्षामदेवो अत्युतादिग्निः प्रथमोऽधिगमेभ्यो अध्वरेषु धनाच भूतानद्युश्चरस्ति काञ्चाग्ने तरवं विप्रेस्तदपञ्चसोपगमायुत्वा गोप्रजुष्टमहेशो निषिक्तं तवेन्द्रो विष्णोरणसञ्चरेम नागस्तपृष्ठमो संवदानो वैष्णवीं लोकयमादियन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् श्री महाकाली महालक्ष्मी महासरस्वत्यै नमो नमः ओम अश्वदाय चकोदाय धनदाय महादये धर्म्ये सदां देवी सर्वकामार्थसिद्धये ओम या परमेर्या अगलीना इदा यावरणीर्या बलापुष्पायाश पुष्पनेः बृहत्पतिप्रसदास्तानो मुञ्चत्वगुम्बदः हरिद्राभीतसंयुक्ता सर्वाभरणभूषिता सर्वालङ्कारमुख्याहि देवत्वं प्रतिगुप्यताम् भद्रं कर्णे विष्णुनियामदेवाः भद्रं पश्येमाक्षपर्येत्राः स्थिरैरङ्गैः दुष्टभागं स्तुनोभिः विषयमदेवैदं यदायुः स्वस्तिन इन्द्रो वृद्धश्चवाः स्वस्तिन पूजा विश्ववेदाः स्वस्तिनस्तारिक्षरिष्टनेमिः स्वस्तिनो बृहस्पतिर्ददातु वनस्पतिर्दोपेतो गन्धासु दोपोत्तम आग्नेयदेवानां दोपोदं मधुपुरां दूरसुदूर्वतो गन्तं दूरगम्योऽस्मान् दूरगम्योर्वयं वयं दूर्वामः घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो धर्मधर्मेभ्यो नमस्ते अस्त्ररूपेभ्यः प्रत्यक्षदुपदीपान्तरशुद्धाचमनीयं समर्पयामि औद्रार्थं नैवेद्यं चतुर्लोपेदं नानावस्तुसमन्वितम् मध्ये मध्ये पानं समर्पयामस्मो बालो वृक्षार्यामि दाचमनीयं समर्पयामि भोगे फलच्च कर्पूरे नागवल्ली दलुतं मुक्ताचृतमक्तं ताम्बूलं मृदुपदं दक्षिणाताम्बूलं समर्पयामि जननी शिवकामिनी जय शुभकारिणी विजय रूपिणी जननी शिवकामिनी अम्मवु नीवे अखिल जगाలకు అమ్మలగన్న అమ్మవు నీవే హనుమంతు అక్కడ ఎంతకుండు ఆడవాళ్ళ ముందుకు వచ్చి ఆరతి పట్టండి అమ్మలగన్న అమ్మవు నీవే నీ చరణములే నమ్మితినమ్మ నీ చరణములే నమ్మితినమ్మ జయముల నీయవే అమ్మ భవానీ जननी शिवकामिनी जय शुभकारिणी विजय रूपिणी जननी शिवकामिनी नीदरिनुन्ना
श्रीनिवासाय श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् ॐ सत्तर इन्द्रो वृद्धिष्यमाः सत्तर पूजा विश्ववेदाः सत्तनस्तादुच्चरिष्टनेमिः सत्तनो बृहस्पतिर्ददातु मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदन मङ्गलं पुण्डरीकाक्ष मङ्गलं गरुडध्वज श्रीकनकदुर्गादेवताय नमो नमः आनन्दमहामङ्गलकर्पूरतेजो नीराजनदीपं दर्शयामि नीराजनान्तरशुद्धाचमनीयं समर्पयामि भगवान् दर्शयाम रक्षां धारयामि नमस्करोमि हर नमः पार्वतीपतये शिव हर हर महादेव हर शंभो शंकर हर शिव माता अन्नपूर्णेश्वरी माता की जय। काशी विशालाक्षी अन्नपूर्ण समेत काशी विश्वनाथ भगवान की जय। त्र्यंबकेश्वर भगवान की जय। कोल्हापुरी महालक्ष्मी माता की जय। नमः पार्वतीपतये शिव हर हर महादेव हर शंभो शंकर हर शिव ओम राधाधिराजाय प्रसय्यताहिने नमो वयं वै शवनाय कुर्महे समे कामान काम कामाय मध्यम कामेश्वरो दुर्गा माता की जय। ओम बीजदे लक्ष्मी च वत्नो अहोरात्रे पार्श्वे नक्षत्रानुरूपम् अश्विनो व्याप्तं नित्यं मनिशान अमुं मनिशान सर्वं मनिशान लक्ष्यं ज्योराग्निमहे गातुं यज्ञाय गातुं यज्ञपदे धैर्ये स्वस्तिरुत्तरः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगादवेशजं सम्नो अस्तद्युपदे सन्तदुष्पदे अश्वदायि च बोधायि धनदायि महाजने धनं मे सदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्यैश्वाजानुगोरतं प्रधानां भूतिमन्ता आयुष्मन्तं कुरोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां ह्रीमीश्वरीं चन्द्रसूर्यानि सर्वाभां श्रीमहालक्ष्मी उपास्महे धनमग्रधनं वायुर्धनं सूर्यो धनं वधुः धनमिन्द्रो बृहस्पतिर्वरणं धनमश्नुते वैनते यशोमं शुभसोमं सूर्यः सोमं धनस्मसोमनोमक्षं ददाति सोमिनि न क्रोधो न समाश्चर्यं न लोभो नाशिवावधिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जने सदा रसं कृतविद्युतः रोहन्त सर्वबीजानो ब्रह्मदिशो ओजहि पद्मप्रिय पद्महस्ते पद्मालये पद्मदायिताक्षि विष्णुप्रिय विष्णुमनोनुकूले पद्मासपद्मं वैष्णवदस्ताम् ॐ शतं जीव शरदो वर्धमान इत्थवनगमो भवति शतमधिशतं दीर्घमायुः वर्धयेना वर्धयन्ति शतमेन शतमात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमधिशतं दीर्घमायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षविस्तनेः स्वस्ति नो बृहस्पतिर्ददातु आषाढमासपर्वदर्शन्दर्भेण उन्नत घोडिवे कार्यक्रम शुभसन्दर्भेण विशेष पूजा पुण्यफल योगितानुग्रहसिद्धिरस्तु आचन्द्रार्कवंशगोत्राभिवृद्धिरस्तु ॐ रोचनो रोचमानश्चोभनश्चोमान कल्याणः सम्पूर्ण पार्वती परमेश्वरानुग्रहसिद्धिरस्तु दीर्घसुमङ्गले भव व्यापार उद्योगपरेण धनाभिवृद्धिरस्तु विद्यापरेण सरस्वती कृपा कटाक्ष शारदा देवानुग्रहसिद्धिरस्तु दीर्घसुमङ्गले भव उन्नत विद्या योगतानुग्रहसिद्धिरस्तु शतमानं भवति शतायुः पुरुषेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते श्रीयं वरदस्तमायुष्यमारोग्यायिदा शुभशोभमानन्दनन्दानि वसन्तु पुत्रलाभं सततं दीर्घं दीर्घमायुः शतमानं भवति शतायुः पुरुषेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते ॐ नागेन्द्रार्कं शुभोदास्तु